हरिः ओं सर्वेभ्यो नमस्काराः। अधुना प्रार्थनाश्लोकान् वदामि। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। मन्नाथ श्रीजगन्नाथो मद्गुरुः श्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। ओम शांति शांति शांतिः। एषः अस्माकं सप्तमः पाठः अस्ति। टिप्पणीं प्रदर्शयामि। एषा टिप्पणी दृश्यते वा? आं महोदय। परिचयः अस्माकं सप्तमः पाठः। अत्र प्रवेशग्रन्थः इति दोषेण प्रतिपत्रं लिखामि। परिचयग्रन्थे अस्माकं प्रथमः पाठः। आदौ गृहकार्यस्य उत्तराणि एकवारं पश्यामः। कस्य लोकः दासायते यस्य आशा दासी तस्य लोकः दासायते। क्षणमेकं, भगिनी पृच्छति आगमिष्यामि वा इति। अहम् अवश्यम् इति लिखामि। सीमा भगिनी। यस्य आशा दासी तस्य लोकः दासायते इति उत्तरम्। दासी इत्यस्य पर्यायपदं किम् अस्ति? सेविका। दासायते इत्यत्र कः प्रत्ययः? क्यङ्। तेषाम् इत्यस्य किं प्रातिपदिकं? तद्। दकारान्तः द। कथं भूताः साधवः? तीर्थभूताः साधवः। किं कालेन फलति? न महोदय। सेविका। दासी इत्यस्य सेविका। सेविका। धन्यवादः। कथं भूताः साधवः? तीर्थभूताः साधवः। किं कालेन फलति? तीर्थं कालेन फलति। सद्यः इत्यस्य विपरीतार्थकं पदं किं? कालेन, क्षम्यतां, कालेन, असकृत्, विलम्बेन इति एतानि पदानि सन्ति। अस्मिन् श्लोके विशेष्य विशेषणभावस्य उदाहरणं किम्? अत्र अस्ति तीर्थभूताः साधवः। तीर्थभूताः इति विशेषणं पदं, साधवः इति विशेष्यं पदं। केचन पुण्यं दर्शनं पुण्यम् इत्यपि लिखितवन्तः। तदपि अधुना साधु इति वदामि। अग्रे इतोपि अस्माकं स्पष्टतां भवति। फलति इत्यत्र कः धातुः? फल् इत्येव धातुः, फल् धातुः। पुनः अत्र भवन्तः सूक्ष्मतया पश्यन्तु। सः ग्रामं गच्छति। सः इति एकवचने अस्ति। तस्य तृतीया विभक्तिरूपं तेन, पुल्लिङ्गे अस्ति, अतः तेन। ग्रामं द्वितीया विभक्तिरूपं, तस्य प्रथमा विभक्तिरूपं भवति ग्रामः। ग्रामः। अत्र गम् धातुः, यकारः योजनीयः, गम्य। पुनः आत्मनेपदिरूपं गम्यते। ग्रामः गम्यते। ग्रामः इति पदम् एकवचने अस्ति, अतः गम्यते इति पदमपि एकवचने भवति। विद्यार्थिन्यः गीतां लिखन्ति। अत्र आदौ किं पदमस्ति इति ज्ञातव्यं। विद्यार्थिन्यः, विद्यार्थिनी, विद्यार्थिन्यौ, विद्यार्थिन्यः, नदी, नद्यौ, नद्यः। विद्यार्थिनी, विद्यार्थिनी नाम छात्रा, बालिका छात्रा, स्त्री छात्रा। विद्यार्थिन्यः। तर्हि अस्य तृतीया विभक्तिरूपं बहुवचने एव भवेत्। नद्या, नदीभ्यां, नदीभिः। विद्यार्थिन्या, विद्यार्थिनीभ्यां, विद्यार्थिनीभिः इति विद्यार्थिनीभिः इति तृतीया विभक्तिरूपं। गीतामित्यस्य गीता,
लिखन्ति अत्र विद्यार्थिन्यः लिखन्ति इत्यस्ति किन्तु अत्र प्रथमा विभक्ति पदं भवति गीता गीता इति एकवचने अस्ति अतः लिख्यते न तु लिख्यन्ते इति दोषः लिख्यते गीता लिख्यते काभिः लिख्यते विद्यार्थिनीभिः लिख्यते अत्र प्रश्नः अस्ति वा अस्तु स्पष्टम् इति अहं भावयामि धनिकाः धनं यच्छन्ति धनिकाः कः प्रश्नः गीता हाउ इट इज गीता सर गीताम् इति अस्ति अत्र द्वितीया विभक्तौ परिवर्तनकाले यत् पदं द्वितीया विभक्त्याम् अस्ति तत् प्रथमा विभक्तिं प्राप्नोति अत्र पर्पल वर्णे यदस्ति कर्तरि प्रयोगः ब्लैक कलर मध्ये यदस्ति कर्मणि प्रयोगः प्रयोग परिवर्तनम् अतः कर्मपदं प्रथमा विभक्तिं स्वीकरोति गीता इति भवती ह्यस्तनपाठे भवती आसीत् वा आं महोदय अस्तु अस्तु धनिकाः धनं यच्छन्ति धनिकाः तृतीया विभक्ति रूपं धनिकैः रामैः धनं नपुंसकलिङ्गं पदमस्ति अतः धनम् इत्येव प्रथमा विभक्तौ दीयते धनम् एकवचने अस्ति अतः धनं दीयते अत्र एवं पेरिंग अस्ति धनं दीयते गीता लिख्यते ग्रामः गम्यते किन्तु अत्र कथं पेरिंग अस्ति गच्छति सः गच्छति विद्यार्थिन्यः इति बहुवचने अस्ति क्रियापदं प्रथमा विभक्त्यन्तं पदम् अनुसरति लिखन्ति धनिकाः इति बहुवचने अस्ति अतः यच्छन्ति इत्यपि बहुवचने अस्ति अत्र भक्ताः इति बहुवचने नमन्ति इत्यपि बहुवचने किन्तु कर्मणि प्रयोगे भक्तैः ईश्वरः नम्यते नर्तकी नर्तकी अत्र भक्तैः अथवा भक्ताभिः अपि शक्यते भक्ताभिः अहं पुल्लिङ्गं मत्वा भक्तैः लिखितवान् यदि भक्ता इति स्त्रीलिङ्गं पदं स्वीक्रियते चेत् तदा भक्ताभिः इति भवति रूपम् नर्तकी अलङ्कारं करोति नर्तक्या अलङ्कारः क्रियते नर्तक्या अलङ्कारः क्रियते इति अत्र अनुसरणं क्रियापदं प्रथमा विभक्त्यन्तं पदम् अनुसरति अत्र करोति इति पदं किं पदम् अनुसरति नर्तकी इति पदम् अनुसरति क्षम्यतां महोदय ईश्वरः नम्यते एकवचनरूपं किम् अस्ति महोदय ईश्वरः ईश्वरः इति एकवचने अस्ति किल रामः न नम्यते एकवचनरूपं नम्यते नम्यते इति नम धातुः नमति कर्तरि प्रयोगे नमति कर्तरि प्रयोगे नमति नमतः नमन्ति नमन्ति कर्मणि प्रयोगे आत्मने पदि रूपं स्वीकरोति तदा नम्यते नम्येते नम्यन्ते गम्यते गम्येते गम्यन्ते एतानि सर्वाणि रूपाणि अत्र अस्मिन् जालस्थाने सन्ति एकवारम् अहं दर्शयामि इदानीं पट् धातुं स्वीकुर्मः पट् अत्र किं लिखितमस्ति कर्तरी इति लिखितमस्ति दृश्यते वा कर्तरी लट्लकारः पठति पठतः पठन्ति इदानीम् अत्र डौन् एरो मार्क् अस्ति भावकर्मणोः इति अस्ति इत्युक्ते भावे कर्मणि च भावकर्मणोः इति सप्तमी विभक्तिः द्विवचनं रूपं भावकर्मणोः अत्र किम् अस्ति लट्लकारः भावकर्मणोः पठ्यते पठ्येते पठ्यन्ते पठ्यसे पठ्येथे पठ्यध्वे पठ्ये पठ्यावहे पठ्यामहे एवं लृट्लकारः कर्तरि किमस्ति पठिष्यति पठिष्यतः पठिष्यन्ति पठिष्यसि पठिष्यतः पठिष्यथ
पठिष्यामि, पठिष्यावः, पठिष्यामः। किन्तु कर्मणि किं रूपं भवति? पठिष्यते, पठिष्येते, पठिष्यन्ते। यथा वन्दिष्यते, वन्दिष्येते, वन्दिष्यन्ते। पठिष्यसे, पठिष्येथे, पठिष्यध्वे। पठिष्ये, पठिष्यावहे, पठिष्यामहे। आत्मनेपदी रूपाणि किंचित कष्टं भासते वा अवगम्यते वा? महोदय, कर्मणि प्रयोगे परस्मैपदी धातु आत्मनेपदी पदं सत्यं। पूर्वं परस्मैपदी धातुः अस्ति चेत् कर्मणि प्रयोगे तत् आत्मनेपदी रूपं प्राप्नोति। आत्मनेपदी रूपं धातुः अस्ति चेदपि यकारस्य योजनेन नूतनम् आत्मनेपदी धातुः भवति। एकवारं तदपि दर्शयामि। वन्दते इति पश्यामः। वन्दते। इदानीम् अत्र वन्दते, वन्देते, वन्दन्ते एषः आत्मनेपदी अस्ति। परस्मैपदी रूपं नास्ति वन्द् धातोः। इदानीं कर्तरि वन्दते, वन्देते, वन्दन्ते। इदानीम् अस्य एव धातोः कर्मणि किं रूपं भवति? वन्द् पुनः यकारस्य योजनं वन्द्य, तदनन्तरं तिङ् प्रत्ययः वन्द्यते, वन्द्येते, वन्द्यन्ते। वन्द्यसे, वन्द्येथे, वन्द्यध्वे। वन्द्ये, वन्द्यावहे, वन्द्यामहे। लृट् लकारस्य रूपं पश्यामः। आदौ कर्तरि पश्यामः, नो चेत् अस्माकं भ्रमः भवति। कर्तरि किम् अस्ति? वन्दिष्यते, वन्दिष्येते, वन्दिष्यन्ते। वन्दिष्यसे, वन्दिष्येथे, वन्दिष्यध्वे। वन्दिष्ये, वन्दिष्यावहे, वन्दिष्यामहे। इदानीं कर्मणि लृट् लकारस्य रूपाणि पश्यामः। लृट् लकार वन्दिष्यते, वन्दिष्येते, वन्दिष्यन्ते। वन्दिष्यसे, वन्दिष्येथे, वन्दिष्यध्वे। वन्दिष्ये, वन्दिष्यावहे, वन्दिष्यामहे। अत्र परिवर्तनं नास्ति। यथा कर्तरि तथैव कर्मणि अपि। लृट् लकारे लृट् लकारे, किन्तु लोट् लकारे परिवर्तनं। वन्द्यतां, तत्र वन्दतां, वन्देतां, वन्दन्तां, किन्तु अत्र यकारः योजितः। वन्द्यतां, वन्द्येतां, वन्द्यन्तां। वन्द्यस्व, वन्द्येथां, वन्द्यध्वं। वन्द्यै, वन्द्यावहै, वन्द्यामहै। एवं लङ् लकारं पश्यामः, इत्युक्ते भूतकालः। अवन्दत, अवन्दत, अवन्देताम्, अवन्दन्त इति कर्तरि। कर्मणि किम् अस्ति? यकारः श्रूयते। अवन्द्यत, अवन्द्येताम्, अवन्द्यन्त। अवन्द्यथाः, अवन्द्येथाम्, अवन्द्यध्वम्। अवन्द्ये, अवन्द्यावहि, अवन्द्यामहि। क्रमेण अस्माकं किम् एते सर्वेपि धातवः लकाररूपाणि क्रमेण अस्माकं परिचितानि भवन्ति। एकदा एव सर्वस्यापि ज्ञानम् अस्माकं मनसि न प्रविशति। सा सूक्तिः अस्ति किल प्रवेशस्तरे, कणशः क्षणशश्चैव विद्याम् अर्थं च साधयेत् इति वा? क्षणशश्चैव विद्यामर्थं च साधयेत्। कण इत्युक्ते नाणकं, पेनि। कणशः अर्थस्य सिद्धिः, अर्थः नाम धनं। क्षणः, क्षणः नाम कालः। कालशः अद्य, श्वः, परश्वः, किञ्चित् किञ्चित्, नो चेत् अजीर्णमेव भवति। मनसि सर्वमपि ज्ञानं प्रविश्य ज्ञानं किं करोति? ज्ञानम् अस्मान् प्रमत्तान् करोति। अस्मान् मन्दबुद्धीन् करोति। ज्ञानम् एकदा एव सर्वमपि ज्ञानं प्राप्तुम् अस्माभिः प्रयत्नं न कर्तव्यं। क्रमेण, कालक्रमेण, अद्य किञ्चित्, श्वः किञ्चित् इति क्रमेण। अहं परिचयार्थं
एतानि रूपाणि पुनश्च एतत् जालस्थानं वेब्सैट् दर्शयामि। अस्तु, इदानीं टिप्पणीं प्रति गच्छामि। नर्तक्या अलङ्कारः क्रियते। तर्हि एकवारं परिचयग्रन्थं पश्यन्तु सर्वे। तत्र आङ्ग्लग्रन्थे पेज् नम्बर् 13 पदसङ्ग्रहः इति अस्ति। वोकाब्युलरी अत्र किम् अस्ति? महोदय संशयः अस्ति। आमां पृच्छतु भगिनी, मेघना भगिनी। पूर्वं टिप्पणीं वाक्यानि अस्ति किल? आम्, अत्र वा? आम्, अत्र यच्छन्ति अपि अस्ति, नमन्ति अपि अस्ति। अत्र चतुर्थी विभक्ति न उपयोगं न कृतवन्तः। साधु प्रश्नः भगिनी किं पृच्छति इति सर्वेषां कृते अहं स्पष्टयामि। यदा दानक्रिया भवति तदा चतुर्थी विभक्तिः इति नियमः किल। पिता पुत्राय धनं ददाति। पिता पुत्राय धनं ददाति। यः दानरूपेण यद् वस्तु दीयते, यः जनः तद् वस्तु स्वीकरोति, तद् वाचकं पदं चतुर्थ्या विभक्तौ भवतु इति नियमः। किन्तु अत्र किम् अस्ति? धनिकाः धनं यच्छन्ति। कस्मै यच्छन्ति इति अस्मिन् वाक्ये नास्ति। टु हूम् इट् इस् बीइंग् गिवन् इति अस्मिन् वाक्ये न उक्तम्। यदि वक्तव्यं तर्हि तत्र चतुर्थी विभक्त्यन्तं पदम् आवश्यकं। तर्हि अहं लिखामि दीनजनेभ्यः। अत्र चतुर्थी विभक्ति भवति, किन्तु एतत् पदमेव अहं न लिखितवान्। अतः किमपि पदमत्र चतुर्थी विभक्त्यन्तं पदं नास्ति। अस्य उत्तरं स्पष्टं वा? किन्तु यदि कर्मणि प्रयोगः यदि वयं कृतवन्तः तर्हि कथं कर्तव्यम्? अस्तु, साधु प्रश्नः। यदि अत्र एतदपि पदं स्यात्, दीनजनेभ्यः, इदानीं परिवर्तनं भवति केवलं प्रथमा विभक्त्यन्तं पदं द्वितीया विभक्त्यन्तं पदं। केवलम् एतयोः पदयोः एव विभक्ति परिवर्तनं भवति। अन्यानि पदानि षष्ठी विभक्तौ वा पंचमी विभक्तौ वा चतुर्थी विभक्तौ वा अन्यानि पदानि यानि भवन्ति तानि तथैव तिष्ठन्ति। इदानीम् अत्र एवं लिखामि, धनं दीनजनेभ्यः दीयते। एवमेव उत्तरं। परिवर्तनं धनिकाः इति प्रथमा विभक्तौ अस्ति, तत् तृतीया विभक्तिं स्वीकरोति। धनम् इति द्वितीया विभक्तौ अस्ति, तत् धनम् इति प्रथमा विभक्तिं स्वीकरोति। अन्यानि पदानि यानि चतुर्थी विभक्त्यन्तानि दीनजनेभ्यः, तथैव कर्मणि अपि दीनजनेभ्यः इत्येव रूपं भवति। अस्तु अस्तु। द्वितीयः प्रश्नः आसीत्, अत्र नमस्कारक्रिया अस्ति, तर्हि किमर्थं चतुर्थी विभक्तिः नास्ति इति। यथा वयम् अष्टोत्तरवेलायां वदामः, ईश्वराय नमः, राघवेन्द्राय नमः, परमपुरुषाय नमः, किन्तु अत्र तु ईश्वरम् इति अस्ति। कथं द्वितीया विभक्तिः, किमर्थं चतुर्थी विभक्तिः नास्ति? तत्र कः नियमः इत्युक्ते, यदा नमः इति पदम् अस्ति, अत्र नमः इति अव्ययम् अस्ति। पुनः तथैव स्वस्ति, स्वधा, वषट्, स्वाहा, वषट्, स्वाहा, यदा एतानि पदानि भवन्ति तदा चतुर्थी विभक्तिः। किन्तु अत्र नमः इति अव्ययं नास्ति, नमन्ति इति क्रियापदमस्ति, अतः द्वितीया विभक्तिः शक्यते। अस्तु अस्तु। नम्यन्ते नमः महोदय। किं भगिनि? नमन्ति कर्मणि बहुवचनरूपाणि, नम्यन्ते न महोदय। नमन्ति इत्यस्य कर्मणि रूपं बहुवचने नम्यन्ते, नम्यते, नम्येते, नम्यन्ते। साधु।
It is written as namyate only, no sir, there. किमर्थम् That अत्र was- नम्यते अस्ति? बिकास् ईश्वरः इति एकवचने अस्ति. It was ईश्वराः. Okay. Then we can write नम्यन्ते. Okay, okay. It has to follow, the kriya padam has to follow the padam which is in prathama vibhakti. Prathama vibhakti padam here is Ishvaraha, which is in ekavachanam. So namyate also has to be in ekavachanam. Yeah. Thank you. That is what the confusion is. चिन्ता नास्ति. अस्तु, अग्रे गच्छामः. पदसङ्ग्रहः, पेज् नम्बर् 13. भवतां सर्वेषां हस्ते अस्ति इति चिन्तयामि. किं वक्तव्यम् इत्युक्ते, संस्कृतभाषायां प्रतिपदम् अथवा संस्कृतभाषायां सर्वाणि पदानि, प्रायः सर्वाणि पदानि, प्रायः नाम 99% 99% 99% धातुतः एव उत्पन्नानि. 99% of all the words in Sanskritam language originate from dhatuh. The dhatuh, pat is the dhatuh. Pathati is a kriya padam. So when we add a pratyaya to pat, it will become a padam. Sometimes it will become kriya padam. Sometimes it will become nama padam. Nama padam means shabdah. That is the structure of Samskrita Bhasha. All the words, 99% of the words originate from some dhatu or the other. That is why in Parichaya, every chapter they will introduce us to at least 3, 4 or 5 dhatu padani and help us understand the various derived words from this dhatu padam, which we will use in all the lessons, and that is how we are going to increase our vocabulary. Pada sangraha, padanam sangraha, sangraha nama samuhaha, padanam samuhaha. Tarhi atra first kriya padam which has been given to us is, so remember, when you add a ting pratyaya, ting, the name of the pratyaya is ting, then it becomes a kriya padam. Example, and that ting pratyaya is there in different lakaras. Pat iti dhatuh. Asya dhatuh kaha artah? To read. Kartari lat lakare kim rupam bhavati? Pathati. Aham kevalam prathama purushasya ekavachanasya rupam atra likhitavan. Kintu sarvani rupani asmabhihi jnatavyani. Nidarshanartham, सूचनार्थम एकम रूपम अत्र लिखितम पठति. कर्मणि लट्लकारे किम रूपम भवति? पठ्यते. कर्तरि लृट्लकारे किम रूपम भवति? पठिष्यति. एतानि रूपाणि एव अस्माकं ग्रन्थे अपि लिखितानि सन्ति. अतः अहं टिप्पण्यामपि एतानि 3 एव रूपाणि लिखितवान्. किन्तु अधिकानि रूपाणि अपि अस्माभिः अभ्यसनीयानि. अहम् अत्र गूगल स्प्रेडशीट एकम् उद्घाटितवान्. कथं कर्तव्यम् एवमेव भवन्तः अपि स्व ग्रन्थेषु अथवा स्व पत्रेषु लिखन्तु. अनन्तरम् अहं कथं लेखनीयम् इति सूचयामि. पट् इति धातुः कः अर्थः? आङ्ग्लभाषया अथवा कन्नडभाषया लिखन्तु. टु रीड्. पुनः अत्र उपरि लिखामि कर्तरि इति लिखामि. 5 वारं लिखामि. 5 वारं लिखामि. तर्हि अत्र लट्लकारः, लट्, तदनन्तरं लृट्लकारः, लङ्लकारः, लोट्लकारः, विधिलिङ्लकारः. अहं केवलं लिङ् इति लिखामि. विधिलिङ्लकारः. 5 अपि लकाराः अत्र लिखिताः. एते 5 लकाराः अपि कर्तरि. तर्हि अत्र किं भवति? पठति. लृट्लकारे पठिष्यति. लङ्लकारे अपठत्. लोट्लकारे पठतु. लिङ्लकारे पठेत् इति 5 रूपाणि लिखितानि. अहं किं करोमि, किञ्चित् अत्र फ्रीस् पेन्स् इति करोमि. तदा वयं किञ्चित् अग्रे गन्तुं शक्नुमः.
2 columns. इदानीम् एतानि एते पञ्च लकाराः एते क्षम्यताम् एते पञ्च लकाराः कर्मणि अपि भवन्ति किल एते पञ्च लकाराः कर्मणि अपि भवन्ति अतः अत्र एवं लिखामि उपरि कर्मणि बृहती करोमि चिन्तां मा करोतु कर्मणि कर्मणि क्षम्यताम् कदाचित् गूगल् शीट्स् इतस्ततः गच्छति कर्मणि कर्मणि लट्लकारे किं भवति कोऽपि वदतु पठ्यते पठ्यते लङ् लकारे किं भवति अपठ्यते लङ् लकारः भूतकालः वन्द् धातोः भूतकालरूपं किम् अवन्दत अपठ्येत अत्र लिखामि अवन्दत इति वन्द् धातोः कर्तरि कर्तरि अत्र समानं रूपम् अपठ्यत ओके इदानीं लोट् लकारे वन्दताम् इति रूपं तर्हि अत्र किं रूपं भवति पठ्यताम् पठ्यताम् लिङ् लकारे वन्देत इति अस्ति तर्हि अत्र किं भवति पठ्येत पठ्येत पठेत् इति कर्तरि कर्तरि पठेत् कर्मणि पठ्येत इति पठ्येत इति लृट् लकारे मम अपि भ्रमः अस्ति अतः अहं धातुपाठं पश्यामि पठति कर्मणि पठिष्यते पठिष्यते इति रूपम् पठिष्यते सः यकारः पठ्यते अपठ्यत पठ्यतां पठ्येत किन्तु लृट् लकारे यकारः नास्ति पठिष्यते क्लास् एवं भवन्तः आवलीं कुर्वन्तु लिखन्तु अहो कति रूपाणि किम् अहं स्मरामि वा इति चिन्तां मा कुर्वन्तु केवलं लिखन्तु लिखन्तः गच्छन्तु परिचयः भवतु परिचयः नाम मम मनसि अस्माकं परिचयः नाम एतत् पदं मया कदाचित् श्रुतं मया कदाचित् पठितं किन्तु अहं न स्मरामि अधुनापि अहमेव न स्मृतवान् तत्र कर्मणि लृट् लकारस्य किं रूपम् इति सर्वदा स्मरणे न भवति किन्तु लिखन्तु येषाम् एतत् कार्यम् अधिकं भासते ते त्यजन्तु केवलं ग्रन्थे 3 रूपाणि लिखितानि केवलम् एतानि 3 रूपाणि एव भवन्तः लिखन्तु अहं तु 10 रूपाणि अपि दर्शितवान् अस्तु किञ्चित् वाक्यप्रयोगं कुर्मः दक्षः प्रपौत्रः कथापुस्तकं पठति अत्र विशेषणं पदं किम् अस्ति विशेषणं पदं दक्षः दक्षः नाम यः शीघ्रं शीघ्रं कार्यं करोति सम्यक् शीघ्रं कार्यं करोति सः दक्षः इति उच्यते दक्षः प्रपौत्रः नाम पुत्रस्य पुत्रस्य पुत्रः ग्रेट् ग्रांड सन् पुत्रस्य पुत्रस्य पुत्रः कथापुस्तकं पठति तर्हि अत्र पठति इत्यस्य एकम् उदाहरणम् इदानीं पठ्यते इति अस्ति एतदेव वाक्यम् अहं कर्मणि लिखामि दक्षेण प्रपौत्रेण दक्षः प्रपौत्रः इति प्रथमा विभक्त्यां दक्षेण प्रपौत्रेण इति तृतीया विभक्त्यां कथापुस्तकम् अत्र प्रथमा विभक्ति
द्वितीया विभक्त्यां कर्मणि प्रथमा विभक्त्यां पठति पठ्यते इति भवति। अत्र क्रियापदम् एतत् पदम् अनुसरति, अत्र क्रियापदं प्रपौत्रः इति पदम् अनुसरति। उभयत्रापि एकवचने एव अस्ति। दक्षेण प्रपौत्रेण कथापुस्तकं पठ्यते। इदानीं पठिष्यति सुलभं पदं। प्रपौत्री, प्रपौत्री नाम पुत्रस्य पुत्रस्य पुत्री। प्रपौत्री, प्रपौत्री रघुवंशं पठिष्यति। रघुवंशम् एकं महाकाव्यम् अस्माकं परिचय पाठ्यक्रमे अस्ति तद् महाकाव्यं। प्रपौत्री रघुवंशं पठिष्यति इति त्रीणि वाक्यानि। अत्र धातुः प्लस तिङ् प्रत्ययः इस् इक्वल् टु क्रियापदम् इति लिखितवान्। इदानीं धातुः प्लस कृत् प्रत्ययः, कृत् इति एकः एव प्रत्ययः न, अत्रापि तिङ् इति एकः एव प्रत्ययः न। It is an indicator for many pratyayas. It's like a short form. Ting is a short form to indicate a group of pratyayas. Krit also is a short form to indicate a group of pratyayas. Those pratyayas which belong to the group called krit are there here. All these which I have indicated, no, krit pratyayaha. When you add krit pratyayah to a dhatu, it becomes a namapadam. That means it will have vibhaktis, it will have vachanam, it will become a shabda. It will get transformed into a shabda. And sometimes when you add a krit pratyaya, it will also become an avyayam. Avyayam means vibhakti rupani vachana rupani na bhavanti. Samanam rupam bhavati sarvada. Trishu kaleshu sarveshu bhaveshu sarveshu vachaneshu sarvasu vibhaktishu samanam rupam ityukte tatpadam avyayam iti uchyate. So here they have taught us in our pada sangraha. First pratyaya that they are teaching us is tavyat. Second pratyaya that they are teaching us is aniyar. Third pratyaya that they are teaching us is kta. Then they are teaching us ktavatu. Then they are teaching us shatru. So these are some 5 pratyayas which are there in the krit pratyaya gana. Now I have used different colors to give you the clarity that some pratyayas, when you add them, you can use them only in karmani vakyam. You can't use them in kartari vakyam. And some pratyayas you can use them only in kartari vakyam. You cannot use them in karmani vakyam. Therefore, pratyayas are also divided into whether they are for karmani prayoga or whether they are for kartari prayoga. Tavyat, aniyar, kta, they are all for karmani prayoga. Ktavatu, shatra, these 2 pratyayas in blue color are for kartari prayoga. Pratyayasyapi prayoga vaishishtyam bhavati. Kechana pratyayaha kevalam kartari prayujyante. Anye kechana pratyayaha kevalam karmani prayujyante. Etad jnanam api asmakam bhavatu. इदानीं रूपं पश्यामः। तव्यत्, पठ् धातोः तव्यत् प्रत्ययस्य योजनेन पठितव्यः इति पुल्लिङ्गे, पठितव्या इति स्त्रीलिङ्गे, पठितव्यम् इति नपुंसकलिङ्गे। अनीयर् प्रत्ययं पश्यामः। पठनीयः इति पुल्लिङ्गे, पठनीया इति स्त्रीलिङ्गे, पठनीयम् इति नपुंसकलिङ्गे। इदानीम् एतेषां षण्णां पदानाम् अर्थम् अवगच्छामः। रूपं दृष्टं, किन्तु कः अर्थः? पठितव्यः इति पदस्य कः अर्थः? पठनीयम् इति पदस्य कः अर्थः? तदर्थम् अहं 3 वाक्यानि अत्र लिखितवान्। अत्र किं लिखितं? कर्मणि। अतः वाक्यानि अपि कर्मणि एव सन्ति। मया ग्रन्थः पठितव्यः, पठनीयः, समानः अर्थः। तव्यत् अनियर् प्रत्ययद्वयस्यापि अर्थः समानः। माड्लेबेकु अंत अर्थ। संस्कृते किम् उच्यते? विधिः, रूल्, विधिः, माड्लेबेकु, मस्ट डू इति अर्थः। मया ग्रन्थः पठितव्यः अंद्रे I must read the book or the book must be read by me. Sorry, the book must be read by me.
Maya Grantaha Pataniya means the book must be read by me. Maya Gita Patitavya athava Pataniya. Gita must be read by me. Iti arthaha. Maya Mahabharatam Patitavyam athava Pataniyam. Based on the lingam, I have to change the usage of the word. Arthastu vidhihi iti arthaha. Vidhyarthaha. Vidhihi plus arthaha vidhyarthaha. Vidhihi nama must to do. Madlebeku. Prashna. Mahodaya, then we can use either patitavyaha or pataniyaha. Can be both interchanged and used. Yes, interchangeable. Samanaha arthaha. See what happens, some dhatus, when you add tavyat, that word form is very easy to remember. For some dhatus, when you add aniyar, that becomes easy to remember. Whichever is easy, we can adopt. But these two pratyayas are added to all the dhatus. They can be added to all the dhatus. And their meanings are both. Yes, every single dhatu. It can be added to parasmaipadi dhatu, atmanepadi dhatu, and ubhayapadi dhatu. Okay. Now we will see tapratyaya, which you must have already seen in praveshastara. In pullinga patitaha, in strilingam patita, and in napumsakalingam patitam. This is also only for karmani, but exception is there. Exception we'll learn later. Therefore, I have written 3 more sentences. Taya shlokaha patitaha. Shloka was read by her. Taya patrika patita. Newsletter was read by her. Taya sundarakandam patitam. Sundarakanda was read by her. Iti artha. Next, there are 2 more pratyayas. What is the meaning? Arthaha kaha ityukte bhutakalaha. Tat karyam samaptam ityukte patana karyam samaptam iti. Bhutakalaha eva arthaha atra. Tavatu pratyayaha. Patitavan strilinge patitavati. In the grantha, napumsakalinga rupam is not mentioned, but I have mentioned here and put red color because its usage is very less or rare, but just for familiarity I put patitavat. What is the meaning here? It is same bhutakalaha eva kintu kartari prayoge. Again I have written 2 simple sentences. Eshaha patitavan, esha patitavati iti saralam vakya dvayam. Next comes Shatru Pratyayaha. Shatru Pratyaya, first we will see the form. Patan is the form. How to remember that Shatru Pratyaya form is Patan? Means one simple clue. You take Pat Dhatu, and you take its Latlakar, Prathama Purusha Bahuvachanam Rupam. It is Patanti. Then remove the Ti. If you minus ti, patanti minus ti, you will get the Shatru Pratyayantam Rupam, patan. Patanti minus ti, patan. That's an easy shortcut to remember what will be the Rupam if you add Shatru Pratyayaha to any dhatu. Take the dhatus Latlakare, Kartari, Prathama Purushe, Bahuvachanam Rupam and remove ti. Then you will get Patan. This is only applicable only for parasmaipadi dhatus, this shortcut. Then you will get Patan. And then add back ti, you will get Patanti for plural. For Strilinga Prayoga. Patanti. Okay, this is how we remember the form. What is the meaning? We will learn it through a sentence. I have written 2 sentences here. Saha grantham patan ganam shrunoti. Saha grantham patan ganam shrunoti. So patan, as he is reading the book, he is also listening to a song. While reading the book, he is listening to a song. So in English, I think we will say present continuous. Yes. Ide vakya kannadadalli helbekandre henge helbeku? Saha grantham patan ganam shrunoti. ಅವನು ಪುಸ್ತಕವನ್ನು ಓದುತ್ತಾ ಹಾಡನ್ನು ಕೇಳುತ್ತಾನೆ.
That patan is referring to that continuous action. ಓದುತ್ತಾ Correct. ಓದುವುದರ ಜೊತೆಗೆ. Ah, But we don't say ಜೊತೆಗೆ, but we would say ಓದುತ್ತಾ. ಓದುತ್ತಾ. Same thing ಸ್ತ್ರೀಲಿಂಗೆ ಸಾ ಗ್ರಂಥಂ ಪಠಂತಿ ಪ್ರಿಯಂ ಸ್ಮರತಿ. ಪ್ರಿಯಂ ತ್ವಾಪ್ರತ್ಯಯಕ್ಕೂ ಇದು ಶತ್ರುವಿಗೆ ಏನು ವ್ಯತ್ಯಾಸ? ನಾನು ಹೇಳ್ತೀನಿ, ಒಳ್ಳೆ ಪ್ರಶ್ನೆ. ಭಗಿನಿ ಪೃಚ್ಛತಿ ಶತ್ರು ಪ್ರತ್ಯಯಸ್ಯ ತ್ವಾ ಪ್ರತ್ಯಯಸ್ಯ ಮಧ್ಯೆ ಕಹ ಭೇದಃ ಇತಿ ಅಹಂ ಇದಾनीमेव ಅಗ್ರೆ ಸ್ಪಷ್ಟೀಕರಿಷ್ಯಾಮಿ. ತತ್ಪೂರ್ವಂ ಪ್ರಿಯಂ ಇತಿ ಪದಸ್ಯ ಕಹ ಅರ್ಥಃ? ಪ್ರಿಯಃ. ಪ್ರಿಯಃ ನಾಮ ಬಾಯ್ ಫ್ರೆಂಡ್, ಪ್ರಿಯಾ ನಾಮ ಗರ್ಲ್ ಫ್ರೆಂಡ್ ಇತಿ. ಸಾ ಗ್ರಂಥಂ ಪಠಂತಿ ಪ್ರಿಯಂ ಸ್ಮರತಿ. ಕನ್ನಡದಲ್ಲಿ ಅವಳು ಓದುತ್ತಾ ಪ್ರಿಯಕರನನ್ನು ನೆನೆಸುತ್ತಾಳೆ. अस्तु, तर्हि अत्र शत्रु प्रत्ययः. पठत् इत्यपि अस्ति. पठत् इत्यस्य प्रयोगः शक्यते वा? पठत् इत्यस्य पठन् इत्यस्य कृतं पठत् इत्यस्य केवलं पृच्छामि. पठत् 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 उपायं चिन्तयति. वेरी गुड. मित्रं ग्रंथं पठत् उपायं चिन्तयति. मित्रम् इति नपुंसकलिङ्गं पदम्, अतः पठत् इति लेखनीयं. मित्रं ग्रंथं पठत् उपायं चिन्तयति. साधु. इतोपि एकं कलत्रम् इति पदं श्रुतं वा? कलत्रम. कलत्रम नाम भार्या, वाइफ. भार्या वाइफ. कलत्रम नाम भार्या वाइफ. किन्तु नपुंसकलिङ्गं पदं. किमर्थमित्युक्ते संस्कृते लिङ्गं पदस्य भवति, न तु वस्तुनः. कलत्रं ग्रन्थं पठत् उपायं चिन्तयति. तदर्थम् अत्र पठत् इति रूपम्. पठन् पठन्ति पठत्. अस्तु, किञ्चित् अग्रे गच्छामः. इदानीम् अन्ये केचन कृत् प्रत्ययाः अपि सन्ति. त्वा ल्यप् तुमुन् इति प्रत्ययत्रयम्. एते यदा वयम् एतान् प्रत्ययान् योजयामः तदा यत् रूपं सिद्ध्यति तत् अव्ययं भवति. अतः तत् अत्र लिङ्गनिर्देशः नास्ति. पठित्वा इति एकमेव रूपं, प्रपठ्य इति एकमेव रूपं, पठितुम् इति एकमेव रूपं. पठित्वा पठन कार्यं कृत्वा इति अर्थः. एकं कार्यं समाप्य अन्यत् कार्यं करोति इति अर्थः. अहं पाठं पठित्वा भोजनं करोमि. आदौ अहं पठनं करोमि, पठनं समाप्य तदनन्तरम् अहं भोजनं करोमि इति त्वा प्रत्ययस्य अर्थः. शत्रु प्रत्ययस्य कः अर्थः? अहं पाठं पठन् भोजनं करोमि. अहं पाठं पठन् भोजनं करोमि इत्युक्ते अहं पठनं करोमि, तदा एव तस्मिन्नेव काले अहं भोजनमपि करोमि. इत्युक्ते कार्यद्वयम् एकदा एकस्मिन्नेव काले अहं करोमि इति अर्थः. भगिनी स्पष्टं वा? While doing, no sir? While doing इति शत्रु प्रत्ययस्य अर्थः. शत्रु. पठित्वा इत्यस्य आफ्टर् इति अर्थः. आदौ पठनं करोमि, पठनस्य अनन्तरं भोजनं करोमि. पठित्वा, पाठं पठित्वा, आफ्टर् रीडिंग भोजनं करोमि, खादामि. प्रपठ्य. प्रपठ्य इत्यस्यापि समानः अर्थः. यथा पठित्वा तथैव प्रपठ्य अपि. ल्यप् प्रत्ययः, त्वा प्रत्ययः, प्रत्ययद्वयमपि समानम् अर्थं बोधयति.
एकं कार्यं कृत्वा अन्यत् कार्यं क्रियते इति अर्थः। यत्र उपसर्गः भवति तत्र ल्यप् प्रत्ययः प्रयोक्तव्यः एव। यदि उपसर्गः नास्ति तदा त्वा प्रत्ययः। अत्र प्र इति उपसर्गः। कति उपसर्गाः सन्ति? 22 उपसर्गाः सन्ति। तेषु उपसर्गेषु प्र इत्यपि एकः उपसर्गः। But prapatya does not mean just after reading, because upasarga also has a value to add to the meaning of the word. Prakarshena patitva iti artha means deep reading. Sometimes we just casually read, but when we use the pra upasarga for pat dhatu, it means we are reading it with depth. ಚೆನ್ನಾಗಿ ಓದುದು. ಚೆನ್ನಾಗಿ ಓದದ್ದು. सा प्रपठ्य निद्रां करोति. इदानीं श्वः ಅಧ್ಯಯನ ಅಂತ ಹೇಳ್ಬೋದು. ಅದೇ ಆ ರೀತಿ ಒಂದು ಸ್ವಲ್ಪ ಸ್ಟ್ರೆಸ್ ಮಾಡ್ತಿರೋದು, ಸುಮ್ಮನೆ ಓದ್ತಿರೋದಲ್ಲ, ಇನ್ನು ಸ್ವಲ್ಪ ಮನಸ್ಸಿಟ್ಟು ಓದ್ತಿರೋದು ಅನ್ನೋದು ಅರ್ಥ. ಲೈಕ್ ಹಿಯರ್ ಅಂಡ್ ಲಿಸನ್, ನೋ? ಆ ರೀತಿ. ಸೊ ಸಾ ಪ್ರಪಠ್ಯ ನಿದ್ರಾಂ ಕರೋತಿ. ಪ್ರ ಇತಿ ಉಪಸರ್ಗಸ್ಯ ಪಠ್ ಧಾತೋಃ ಸಂಗಮೇನ ಅತ್ರ ಪ್ರಕರ್ಷೇಣ गभीरं कृत्वा इति अर्थः सिद्ध्यति. प्रपठ्य निद्रां करोति. पठितुम् इति तुमुन्, अत्र कः प्रत्ययः? तुमुन् इति प्रत्ययः. तस्य रूपं किम्? अत्र अहं किं लिखामि इत्युक्ते ब्राकेट् मध्ये किं रूपम् अवशिष्यते इत्यपि लिखामि. त्वा अत्र या तुमुन् इत्यत्र पठितुम् इति रूपं, तदपि अहं लिखामि. अत्रापि किञ्चित् सूचयामि. तव्यत् इत्यत्र किं रूपं भवति? तव्य. अनीयर् इत्यत्र अनीय. त इत्यत्र त. तवतु इत्यत्र तवत् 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 पठितवत् तवत् इति. शत्रु इत्यत्र अन्न इति भवति इति पुल्लिङ्गे. तत्र तदनन्तरं पठन्ति इति पठन्, तदपि अहम् आवरणे लिखामि, अस्माकं स्पष्टता भवति. पठितुम्, एषः पठितुं न इच्छति एव इति एकं वाक्यं. टु रीड्, TO, टु रीड्. पठनकार्यं कर्तुं न इच्छति, पठितुं न इच्छति इति अर्थः. मित्राणि, सुलभं वा कष्टं वा? अभ्यासः, परिचयः, पुनः पुनः पठनं किञ्चित् अपेक्षितं भवति. कठिनता नास्ति, किन्तु बहवः नूतनाः विषयाः, अतः फेमिलियरैजेशन् आवश्यकम्. Although we feel easy, but we need to practice to remember. Yes. अत्र ग्रन्थे अपि you see, for पठ् धातु he has given examples. छात्रः पठति, छात्रेण पठ्यते. Okay, now राधिका JP भगिनी भवती अस्ति वा? अस्ति महोदय, नमस्ते. तर्हि छात्रः पठति तद्वाक्यानि सन्ति किल परिचयग्रन्थे, तानि सर्वाणि वाक्यानि तत्र संस्कृते अपि पठतु. भवत्याः निकटम् आङ्ग्लपुस्तकम् अस्ति वा कन्नडपुस्तकम् अस्ति वा? कन्नडपुस्तकमस्ति. वाक्यमपि पठतु, तत्र वाक्यस्य अनुवादमपि एकवारं पठतु भगिनि. ಪೇಜ್ ನಂಬರ್ 13 ನನ್ನ ಗ್ರಂಥದಲ್ಲಿ 13 ಪದ ಸಂಗ್ರಹ ಅಂದ್ರೆ ವೊಕ್ಯಾಬ್ಯುಲರಿ ಅಂತ ಇರಬಹುದು. ನೀವು ನೋಡಿ ಕನ್ನಡದಲ್ಲಿ ಆ ಪೇಜ್. ಸೆಂಟೆನ್ಸ್ ಮಾತ್ರ ಓದ್ಲಾ ಮೊದಲಿಂದ? ಸೆಂಟೆನ್ಸ್ ಮಾತ್ರ ಓದ್ಲಾ ಮೊದಲಿಂದ ಓದ್ಲಾ ಸರ್? ಅದು ಎಕ್ಸ್ಪ್ಲೇನ್ ಕನ್ನಡ ಮಾಧ್ಯಮ ಪುಸ್ತಕಂ ಪೇಜ್ 13. ಓ ತत्रापि 13 एव साधु. ಛಾತ್ರಃ ಪಠತಿ, ವಿದ್ಯಾರ್ಥಿಯು ಓದುತ್ತಾನೆ. ಛಾತ್ರೇಣ ಪಠ್ಯತೆ, ವಿದ್ಯಾರ್ಥಿಯಿಂದ ಓದಲ್ಪಡುತ್ತದೆ. ಛಾತ್ರಃ ಸಮಾನಾಂತರಂ ಪಠಿಷ್ಯತಿ, ವಿದ್ಯಾರ್ಥಿಯು
छात्रः समानान्तरं न मासानन्तरं मासानन्तरं छात्रः मासानन्तरं पठिष्यति मासानन्तरं ಮಾಸಾನಂತರಂ ಪಠಿಷ್ಯತಿ ವಿದ್ಯಾರ್ಥಿಯು ತಿಂಗಳ ನಂತರ ಓದುವನು. ತ್ವಯಾ ಪುಸ್ತಕಂ ಪಠಿತವ್ಯಂ ನಿನ್ನಿಂದ ಪುಸ್ತಕವು ಓದಲ್ಪಡಬೇಕು. ತ್ವಯಾ ಪುಸ್ತಕಂ ಪಠನೀಯಂ ನಿನ್ನಿಂದ ಪುಸ್ತಕವು ಓದಲ್ಪಡಬೇಕು. ಪಠಿತವ್ಯಂ ಪಠನೀಯಂ ಈ ಎರಡೂ ರೂಪಗಳ ಅರ್ಥವೂ ಒಂದೇ. ತೇನ ಶ್ಲೋಕಃ ಪಠಿತಃ ಅವನಿಂದ ಶ್ಲೋಕವು ಓದಲ್ಪಟ್ಟಿತು. ತೇನ ಗೀತಾ ಪಠಿತ ಅವನಿಂದ ಗೀತೆಯು ಓದಲ್ಪಟ್ಟಿತು. ತೇನ ಪದ್ಯಂ ಪಠಿತಂ ಅವನಿಂದ ಪದ್ಯವು ಓದಲ್ಪಟ್ಟಿತು. ಛಾತ್ರಃ ಪಠಿತವಾನ್ ವಿದ್ಯಾರ್ಥಿಯು ಓದಿದನು. ಸೀತಾ ಪಠಿತವತಿ ಸೀತೆಯು ಓದಿದಳು. ಅಲಸಃ ಪಠನ್ ನಿದ್ರಾಂ ಕರೋತಿ ಸೋಮಾರಿಯು ಓದುತ್ತಾ ನಿದ್ದೆ ಮಾಡುತ್ತಾನೆ. ಸೀತಾ ಪಠಂತಿ ಭೋಜನಂ ಕರೋತಿ ಸೀತೆಯು ಓದುತ್ತಾ ಊಟ ಮಾಡುತ್ತಾಳೆ. ಅಹಂ ಪಠಿತ್ವಾ ಗಚ್ಛಾಮಿ ನಾನು ಓದಿದ ನಂತರ ಹೋಗುತ್ತೇನೆ. ಛಾತ್ರಃ ಪ್ರಪಠ್ಯ ಪರೀಕ್ಷಾಂ ಗಚ್ಚತಿ ವಿದ್ಯಾರ್ಥಿಯು ಚೆನ್ನಾಗಿ ಓದಿದ ನಂತರ ಪರೀಕ್ಷೆಗೆ ಹೋಗುತ್ತಾನೆ. ಅಲಸಃ ಪಠಿತುಂ ನ ಇಚ್ಛತಿ ಸೋಮಾರಿಯು ಓದಲು ಬಯಸುವುದಿಲ್ಲ. पर्याप्तम्. इदानीम् अन्यः कश्चन अहमेकवारं पश्यामि. शरत् महोदयः तत्र प्लूरल् फार्म्स् मध्ये वाक्यानि सन्ति किल तानि भवान् पठतु. किञ्चित् अधस्तात् तस्मिन्नेव पुटः ಮೇಲೆ 8ನೇ ಇವುಗಳು ಬಹುವಚನದ ರೂಪಗಳ ಉದಾಹರಣೆಗಳು. ತ್ವಯಾ ಪುಸ್ತಕಾನಿ ಪಠಿತವ್ಯಾನಿ ನಿನ್ನಿಂದ ಪುಸ್ತಕಗಳು ಓದಲ್ಪಡಬೇಕು. ತ್ವಯಾ ಪುಸ್ತಕಾನಿ ಪಠನೀಯಾನಿ ನಿನ್ನಿಂದ ಪುಸ್ತಕಗಳು ಓದಲ್ಪಡಬೇಕು. ತೇನ ಶ್ಲೋಕಾಃ ಪಠಿತಾಃ ಅವನಿಂದ ಶ್ಲೋಕಗಳು ಓದಲ್ಪಟ್ಟವು. ತೇನ ಕಥಾಃ ಪಠಿತಾಃ ಅವನಿಂದ ಕಥೆಗಳು ಓದಲ್ಪಟ್ಟವು. ತೇನ ಪದ್ಯಾನಿ ಪಠಿತಾನಿ ಅವನಿಂದ ಪದ್ಯಗಳು ಓದಲ್ಪಟ್ಟವು. ಛಾತ್ರಾಃ ಪಠಿತವಂತಃ ವಿದ್ಯಾರ್ಥಿಗಳು ಓದಿದರು. ಬಾಲಿಕಾಃ ಪಠಿತವತ್ಯಃ ಹುಡುಗಿಯರು ಓದಿದರು. ಅಲಸಾಃ ಪಠಂತಃ ನಿದ್ರಾಂ ಕುರ್ವಂತಿ ಸೋಮಾರಿಗಳು ಓದುತ್ತಲೇ ನಿದ್ರಿಸುತ್ತಾರೆ. ನಿದ್ರಾಂ ಕುರ್ವಂತಿ ಹುಡುಗಿಯರು ಓದುತ್ತಲೇ ನಿದ್ರಿಸುತ್ತಾರೆ. ಈ ಕೆಳಗೆ ಕೆಲವು पर्याप्तम्. इदानीं पुनः अस्माकं मम स्क्रीन् शेर् करोमि. एवमेव अग्रे अस्माकं ग्रन्थे गम् धातोः पा धातोः नम् धातोः रूपाणि दत्तानि सन्ति. गम् धातोः टु गो कर्तरि लट्लकारे गच्छति कर्मणि लट्लकारे गम्यते कर्तरि लृट्लकारे गमिष्यति. इदानीम् अहमत्र गूगल् शीट् मध्ये लेखितुम् इच्छामि. मेघना भगिनी अत्र रूपाणि भवत्या वक्तव्यानि. किं भवति? टु गो अस्ति किल अर्थः? टु गो अस्ति. सत्यं टु गो अस्ति. गच्छति गच्छति गमिष्यति गमिष्यति अगच्छत् गच्छतु गच्छेत्. इदानीं कर्मणि रूपाणि. गम्यते वा? गमिष्यते. वेरी गुड.
अगम्यत वेरी गुड गम्यताम् गम्येत येत गम्येत गम्येत क्षम्यतां गम्येत वेरी गुड एक्सलेंट प्रैक्टिस तर्हि एतानि रूपाणि सिद्धानि इदानीम् अत्र अग्रे अहं लकाराणामपि लिखामि अत्र आदौ किं कः प्रत्ययः तव्यत् तदनन्तरम् अनीयर् तदनन्तरं तदनन्तरं तवतु तदनन्तरं शत्रु तदनन्तरं त्वा तदनन्तरं योजनीयं तुमुन् ल्यप् तदनन्तरं तुमुन् ल्यप् तुमुन् इदानीं गम् धातोः पुस्तकं दृष्ट्वा वा अदृष्ट्वा वा कथञ्चित् प्रयत्नं करोतु पुस्तकं दृष्ट्वा अपि भवती वक्तुं शक्नोति पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे तव्यत् इति गन्तव्यं वा गन्तव्यः स्त्रीलिङ्गे गन्तव्यः गन्तव्या गन्तव्यं वेरी गुड पुनः तत् किम् अनियर् गमनीयः वेरी गुड गमनीया गमनीयम् गमनीयम् अस्तु इदानीम् अन्यं पृच्छामि अन्ये के सन्ति अस्माकम् अत्र सर्वेषां नामानि न स्मरामि अपर्णा भगिनी वक्तुं प्रयत्नं करोति वा अपर्णा भगिनी अहं बहिः अस्मि अस्तु, दिवाली चिन्ता नास्ति पुस्तकं नास्ति नाम नागरत्ना भगिनी Nagaratna Bhagini. Audio issue, sorry. No, I can hear. Vadatu, चिन्ता नास्ति. न श्रूयते. अस्तु, राधिका मंगळूरु पुत्तूरु. गतः गता गतं. गतः गता गतं. तवतु गतवान् गतवत्. शत्रु गच्छन् गच्छन्ति. नपुंसकलिङ्गे गच्छति. त्वा गत्वा ल्यप् आगत्य आगत्य. तुमुन् गन्तुं साधु उत्तमम्. एतानि सर्वाणि रूपाणि अस्माभिः साधितानि. तदेव अहम् अत्रापि लिखितवान् टिप्पण्याम्. इदानीं वाक्यरचना कर्तव्या. आदौ राधिका पुत्तूर् गम्यते एकं वाक्यम्. रामेण पाठः गम्यते. पाठः इत्युक्ते रामेण पाठः गम्यते नाम कः अर्थः? ರಾಮನಿಂದ ಪಾಠವು ಓದಲ್ಪಟ್ಟಿತು. ಪಾಠ ಅಲ್ಲ ಪಾಠನೆ ಗಮ್ದಾತ್. ಶಾಲಾ ಗಮ್ಯತೆ. साधु उत्तमं. भवती एव वदतु. गन्तव्यः
The next two words has to be told by Rupa Lakshmi Bhagini. So you can start thinking. Rupa Lakshmi Bhagini. After the two words, again Meghana Bhagini. Gata. Okay, keep thinking. Radhika Bhagini. Tur Radhika Bhagini. Gantavyah. भगिनी अस्ति वा? अस्ति अस्ति महोदय। अस्मि इति वक्तव्यम्। अत्र वाक्यं वक्तव्यं गन्तव्यः। साहाय्यम् अपेक्षितं वा? सीता मन्दिरं गन्तव्यं। गन्तव्यः इति अस्ति अत्र। गन्तव्यः। सीता आपणः गन्तव्यः। सीता आपणः गन्तव्यः। सीतया आपणः गन्तव्यः। साधु। सीतया आपणः गन्तव्यः। इदानीं रूपालक्ष्मी भगिनी गन्तव्या। गन्तव्या स्त्रीलिङ्गं। स्त्रीलिङ्गं पदम्। For Gantavya you have written Sitaya, then Gantavyah Apanah. This is the match here. Okay. Sitaya iti tritiya vibhakti. Karmani prayogah. Remember, tavyat pratyaya is always in karmani. Yeah. Therefore, that is the biggest confusion for me. I'm getting confused. Slowly. That's why we are doing this live practice. Yeah. I will give you a clue, okay? Now, okay. Gantavya means gamana kriya. So you have to go somewhere. That destination, wherever you want to go, find any destination which is in Strilingam. Strilingam, okay. Think of any destination. Ramena Shala Gantavya. Just think of the destination first. Shala is the destination. Shala. That is in Strilingam. Yeah. So then I will write Gantavya here. Correct? Yeah. Now you decide who is going. Anybody can go. Any word you choose. Okay. Just been Tritiya Vibhakti, that's all. Sheela. Sheelaya. Sheelaya. Sheelaya Shala Gantavya. Now next is Gamaniyam. So think of the destination. That Sthana Vachakam Padam Napumsakalinge Bhavatu. Okay. Mandiram. Gamaniyam. केन मंदिरं गमनीयम् अथवा कया मंदिरं गमनीयं तद् इदानीं वदतु। किमपि पदम् मया इत्येव भवतु। मया मन्दिरं गमनीयं। मया मन्दिरं गमनीयम् अतः पाककार्यं न करोमि। साधु। इदानीं मेघना भगिनी गता एंड गतम दीस टू वाक्य रचना कर्तव्या। ताभिः काशी गतम। काशीः गता। ओके। काशी इति अहं चिन्तयामि। एकवारं कोशे पश्यामि। ममापि भ्रमः तत्र काशीः अथवा काशी इति। काशी इत्येव। काशी स्त्रीलिंगं पदम् ईकारान्तः नदी शब्दवत् काशी इति। तर्हि ताभिः काशी गता। साधु वा? गतम्। अहं मन्दिरमेव प्रयोगं करोमि। अथवा वनं। वनं। वनं गतं। कः वनं गतं? कः वनं गतं न
केन वनं गतं? केन वनं गतं? प्रसिद्धम् अस्ति रामायणे, एकः एव वनं गच्छति। अहं नूतनं शब्दं चिन्तयामि। अस्तु भवतु। केन वनं गतम् इव। अस्तु, केन वनं गतम्, एतदेव वाक्यं, केन वनं गतम् इति वाक्यम्। इदानीं पदद्वयं राधिका जेपी। गतवान् गतवती। पदचतुष्टयं भवती करोति। गतवान् गतवती सुलभम् अस्ति, अतः राधिका जेपी। छात्रः शालां गतवान्। छात्रः शालां गतवान्, गतवती। पूजा उद्यानं गतवती। साधु गतवती। गच्छन् प्रज्वलः आपणं गच्छन्। प्रज्वलः आपणं गच्छन्। सीता भोजनं। प्रज्वलः आपणं गच्छन् किं करोति? गच्छन् वाक्यं पूरणीयम्। एतद् वाक्यं पूर्णं नास्ति। दुग्धं क्रीणाति। साधु, दुग्धं क्रीणाति। साधु। गच्छन्ति। अहं देवालयं गच्छन्ति। देवालयं गच्छन्ति। देवं नमति। देवालयं गत्वा देवं नमामि। देवालयं गच्छन्ति। देवालयं गच्छन्ति होगुत्ता फलं क्रीणामि। फलं क्रीणामि। अस्तु। सत्यप्रेमा भगिनी, गत्वा आगत्य गन्तुम्। Excuse me, sir. Does it apply for Uttama Purusha also, sir? Gacchanti? It will apply for Uttama Purusha also. Okay. सत्यप्रेमा भगिनी। महोदय। इदानीं गत्वा आगत्य गन्तुम् एकैकं वाक्यं। गत्वा अहं देवालयं गत्वा नमस्करोमि। देवं नमस्करोमि। अस्तु। आगत्य अहम् आपणम् आगत्य पूजां करोमि। किं करोति? पूजां करोमि। अस्तु। गन्तुं गन्तुं ಹೋಗಕ್ಕೆ ಇಚ್ಛೆ ಪಡೋದಲ್ಲ. ಅಹಂ ಸಂಸ್ಕೃತ गन्तुं संस्कृतं न भवतु। संस्कृतकक्ष्याम् इति भवतु। संस्कृतकक्ष्यां गन्तुम् इच्छामि। संस्कृतकक्ष्यां गन्तुम् इच्छामि। उत्तमम्। धन्यवादः। एवम् अत्र नूतनः धातुः पा। पिबति इति लट्लकारे कर्मणि पीयते। कर्तरि लृट्लकारे पास्यति।
तर्हि इदानीम् अत्र गच्छामः। पा धातुः अर्थः अस्ति टु ड्रिङ्क्। तर्हि कः रूपाणि वक्तुम् इच्छति? Who wants to volunteer? If you raise your hand, I can't see, so you unmute and say aham iti. Astu. Pibat. Kah vadati? Rupalakshmi. Rupalakshmi. Pibati. Lutlakare. Pibishyati. Atra. Pasyati. Sorry. Langlakare. Pibat. Very good. Very good. Pibat. Lord. Pibatu. Very good. Pibatu. Ling lakar. Pibet. Pibet. Idanim karmani. Okay. Granthe लट्लकारस्य रूपं दत्तम् अस्ति। किम् अस्ति ग्रन्थे किं लिखितम् अस्ति? पीयते महोदय। पीयते। तदेव रूपलक्ष्मी भगिनी वदतु। लुट्लकार अनन्तरम् आगच्छामः। लङ्लकारे पीयते लंग लकार है ना। कर्मणि पठ्यते अपठ्यत पीयते अपीयत मैडम अपीय अपीयत अपीयत पठ्यते पठ्यताम पीयते पीयताम पीतवान पीतवान इस तवतु ओके तवतु तवतु पीयताम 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 आ मेलिन रूप नोड्ಕೊಳ್ಳಿ रूपं नाम उपरि यद् रूपं लिखितम् एग्जांपल समानं भवति इदानीं किम् अस्ति पठ्यतां पीयतां पठ्येत पठ्येत पीयेत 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 वेरी गुड अत्र लृट्लकारस्य रूपम् अहं न जानामि अहं लिखामि अनन्तरम् अन्वेषणं कुर्मः ओके पास्यते वा पास्यते एकवारम् अहं तत्र अष्टाध्याय्यां पश्यामि पास्यते इति समीचीनं रूपं वा पापाने भावकर्मणोः लृट्लकार आत्मनेपदं प्रथमपुरुष एकवचनं पास्यते इति समानं उचितं रूपम् इदानीम् अत्र प्रत्ययाः एते प्रत्ययाः कर्मणि सन्ति एते प्रत्ययाः तव्यत् प्रत्ययः अनियर् प्रत्ययः क्त प्रत्ययः पातव्यं पातव्यः इति पुल्लिङ्गे स्त्रीलिङ्गे पातव्य पातव्या पातव्यं पातव्यं वेरी गुड नाउ अनियर् पानीयः पानीय पानीयं पानीयः पानीया पानीयं now when you all are doing puja यदा भवन्तः पूजां कुर्वन्ति तत्र एतत् पदम् आगच्छति वा पानीयं समर्पयामि यस सर कः अर्थः पानीयं समर्पयामि यद् वस्तु पातुं योग्यम् अस्ति यद् वस्तु पातुम् उचितम् अस्ति तद् अहं समर्पयामि इति अर्थः पानीयं समर्पयामि इति किन्तु तत्र पातव्यं समर्पयामि इति प्रयोगः नास्ति यद्यपि प्रत्ययद्वयस्य अर्थः समानः तथापि केषुचित् स्थलेषु अनीयर् प्रत्ययान्तरूपस्यैव प्रयोगः क्रियते पानीयं समर्पयामि तत्र पातव्यं समर्पयामि इति प्रयोगः न उचितः
अस्माकं पूजा प्रक्रियायाम् एतत् पदं श्रूयते, पानीयं समर्पयामि। अस्तु, त किं भवति? पीत। पीतः स्त्रीलिङ्गे? पीता। पीता नपुंसकलिङ्गे? पीतं। पीतं, साधु। इदानीं तवतु प्रत्ययः, तवतु प्रत्ययः शत्रुप्रत्ययः कर्तरि भवति, अतः अत्र उपरि लिखामि कर्तरि। पूर्वं यत् लिखितं तदेव कापी पेस्ट् करोमि, एकनिमिषम्। अत्र कर्तरि, अत्रापि कर्तरि इति लिखामि। किं भवति भगिनी? तवतु प्रत्ययान्तं रूपं? पीतवान्, पीतवती, साधु, पीतवत्, पीतवत्, उत्तमं। शत्रु? पीतं। शत्रु इति तत् लट्लकारस्य पिबन्। पिबन्ति। वेरी गुड, पिबत्। वेरी गुड। रूपाणि साधितानि। ओ, इतोपि 3 रूपाणि सन्ति। त्वा प्रत्ययस्य किं रूपं? पीत्वा। पीत्वा, क्षम्यतां, पीत्वा, पीत्वा। अत्र प्र इति उपसर्गः, आ इति उपसर्गः भवतु, आ। ओके। अपीय। आपीय। मीनिंग महोदय? मीनिंग समानः अर्थः, पीत्वा इत्येव अर्थः। अर्थभेदः किञ्चिदपि अर्थभेदः नास्ति। You said that it is like intense is more like. That is, see, upasarga, relating to upasarga, no, I will take a separate session. Sometimes upasarga will change the meaning. Sometimes upasarga will make the meaning more intense. Sometimes upasarga will stand like a silent person and does not contribute anything. Okay. It is just there for support. It will not contribute. Aatakuntu lekakilla. Like that also it is there. So upasargas are a magical component in Sanskritam. Atra tumun pratyayantam padam kim bhavati? Patum. Patum. Uttamam. Anena asmakam karyam na samaptam. Tadanantaram kim kartavyam? Vakya rachana. Vakya rachana. एतद् पञ्चवाक्यानि दशवाक्यानि कृत्वा पाठं समापयामः। इदानीं I want one volunteer for first 2 words, पीयते and पास्यन्ति. Who wants to नाम उक्त्वा वाक्यानि वदन्तु? Who wants to tell? शरत् महोदय अस्ति वा? पीयते। Whoever wants to tell, whoever tells first, I will write the sentence. यः आदौ वदति तस्य अथवा तस्याः वाक्यम् अहम् पीयते। किं? मया क्षीरं पीयते। मया क्षीरं पीयते। साधु। पास्यन्ति। इंटरनेट प्रॉब्लम। चिंता नास्ति। पास्यन्ति इति वाक्यं वदति वा? शरत् महोदय, भवान् वदतु। पास्यन्ति। युवत्याः भवत्याः क्षीरं पास्यन्ति। अत्र युवत्यः इति भवान् उक्तवान् वा? युवत्यः क्षीरं पास्यन्ति। साधु। युवत्यः बहुवचने, युवती युवत्यौ युवत्यः क्षीरं पास्यन्ति। शरत् महोदय, भवानेव पातव्यम् एकं वाक्यं कर्मणि प्रयोगे। सः आदौ पातव्यम् इति लिखतु। इदानीं किमपि नपुंसकलिङ्गं यस्य पानं शक्यते तद् लिखतु। अत्र नपुंसकलिङ्गं पदम्
इदानीं पातव्यम्। इदानीं न शक्यते। इदानीं पातव्यम्। इदानीं किं पातव्यम्? इदानीं अहं पायसं पातव्यम्। अहम् इति न भवति, तत्र तृतीया विभक्ति मया। इदानीं मया पायसं पातव्यम्। अहम् इत्यस्य प्रयोगः न कर्तुं शक्यते। अहम् इत्यस्य प्रयोगः कर्तरि एव भवति, किन्तु पायसम् इति पदं समीचीनं वा इति कोशे द्रष्टव्यं। पायस इति पदस्य किं लिङ्गम् इति द्रष्टव्यम्। पायसम् इत्यस्य उभयलिङ्गं पुल्लिङ्गे अपि अस्ति, नपुंसकलिङ्गे अपि अस्ति, अतः अत्र दोषः नास्ति। मित्राणि अवगच्छन्ति वा? यदि केवलं पुल्लिङ्गरूपम् अस्ति पायसशब्दस्य, तर्हि अत्र किं भवेत्? पातव्यः इति भवेत्। पायसः पातव्यः। किन्तु पायसम् इति उभयलिङ्गात्मकं पदं, लिङ्गद्वयम् अस्ति एकस्य एव पदस्य, अतः पायसं पातव्यम्। पानीय। अन्यः कोऽपि? पायसं पातव्यं करेक्ट् महोदय। किं किं? मया मधुरं पायसं पातव्यं। साधु, विशेष्य विशेषणभावः। मधुरं पायसं पातव्यं तदपि शक्यते। पानीय। मधुरं क्षम्यतां, मधुरम्। अहं वदामि वा पानीय कृते? वदतु मेघना भगिनी। पानीय। त्वया अधिकं जलं पानीय। अधिकं जलं पानीय। अत्र कः दोषः मित्राणि? जलं नपुंसकलिङ्गे अस्ति, पानीय स्त्रीलिङ्गे अस्ति। अहं पानीय इति पदं न परिवर्तयामि, अत्रैव पदपरिवर्तनं कर्तव्यं। त्वया डैश पानीय। क्षीरं नपुंसकलिङ्गे अस्ति। नपुंसकलिङ्गे अस्ति, तर्हि प्रश्नपदं वदतु। त्वया किं पानीय? किं न शक्यते। त्वया समाप्तं, वाक्यं समाप्तं। त्वया का पानीय। किमपि शक्यते। स्त्रीलिङ्ग अहमपि न जानामि, अतः अहम् उक्तवान् प्रश्नपदं वदतु इति। का पानीय इति। स्त्रीलिङ्गे पानवस्तु किमपि अस्ति वा? रसः इति पुल्लिङ्गे अस्ति, आम्ररसः इति। पायसः पायसम् इति पुल्लिङ्गे नपुंसकलिङ्गे। पातुं किमपि वस्तु अस्ति वा? स्त्रीलिङ्गपदं न स्मरामि मित्राणि। अथवा किम् अपि शक्यते, किन्तु अत्र किम् इति नपुंसकलिङ्गं न, किम् इति अन्यत् एकं पदम् अस्ति यद् अव्ययम् अस्ति, तस्य प्रयोगः शक्यते। किं पानीय इति, तदा अव्ययम् इति। अथवा का पानीय। पीतः। तेन मधुः पीतः। मधु इति हनी नपुंसकलिङ्गं पदमस्ति। मधु, मधुनी, मधूनि। एवं वा? तेन पायसः पीतः। अहं पश्यामि कोशे दर्शयामि एकं। मधु इति यदस्ति, तर्हि अत्र पुल्लिङ्गपदमपि अस्ति। एकनिमिषम्। अस्तु अस्तु, पुल्लिङ्गपदमपि अस्ति। मधु नाम सुरा। पुष्पमधुः अपि पुल्लिङ्गे अस्ति। ओके ओके, पुल्लिङ्गपदम् अस्ति मित्राणि। तत्र मम दोषः, पुल्लिङ्गपदमपि अस्ति, किन्तु पुल्लिङ्गे किम् अस्ति? मधुद्रुमः, सम् ट्री बै नेम् मधु, वसन्त ऋतुः, असुरविशेषः, चैत्रमासः, दैत्यभेदः,
We'll go to Kannada Kosha. Kannada Kosha will be more clear. Kannada Kosha. This part will be more clear. See, in Pullinga, Madhu means Chaitra Masaha. Chaitra Masaha patum na shakyate. Vasanta Rutu patum na shakyate. Ashoka Vruksha patum na shakyate. Sihale Gida patum na shakyate. Hippe Mara patum na shakyate. ಒಬ್ಬ ರಾಕ್ಷಸ ಪಾತುಂ ನ ಶಕ್ಯತೆ. ವಿಷ್ಣುನಿನ ಕರ್ಣ ಮಲದಿಂದ ಹುಟ್ಟಿದ ಒಬ್ಬ ರಾಕ್ಷಸ ಪಾತುಂ ನ ಶಕ್ಯತೆ. ಅತಿ ಮಧುರ ಮಧು ಇತಿ ನಪುಂಸಕಲಿಂಗಂ. ಮಕರಂದಂ ಪುಷ್ಪರಸ ಇತಿ ನಪುಂಸಕಲಿಂಗಂ. ದಟ್ ಈಸ್ ದಟ್ ಹನಿ, ನಪುಂಸಕಲಿಂಗಂ. ಮದ್ಯಪಾನಂ ಇತಿ ನಪುಂಸಕಲಿಂಗಂ. ಜೇನುತುಪ್ಪ ನಪುಂಸಕಲಿಂಗಂ. ಮಧುರ ರಸ ನಪುಂಸಕಲಿಂಗಂ. ಜಲ ಅಥವಾ ನೀರು ನಪುಂಸಕಲಿಂಗಂ. ಕ್ಷೀರ ಅಥವಾ ಹಾಲು ನಪುಂಸಕಲಿಂಗಂ. ಮಧು ಮಧುರವಾದ ಸಿಹಿವಾದ ಏತದ್ ವಿಶೇಷಣಂ. ಅಸ್ತು. ಸೊ ಏಕಸ್ಯ ಏವ ಪದಸ್ಯ ಲಿಂಗಭೇದೇನ ಅರ್ಥಭೇದಃ. ಏಕೆ ಏವ ಲಿಂಗೆ ಬಹವಃ ಅರ್ಥಾಃ. ಪುಲ್ಲಿಂಗೆ तत्र वृक्षः अपि अस्ति, राक्षसः अपि अस्ति. नपुंसकलिंगे मद्यपानम् अपि अस्ति, मकरन्दम् अपि अस्ति. तद् द्रष्टव्यम् अतः अस्माभिः. तर्हि अत्र अतः पायसः पीतः. पीतवती. Sir, for strilinga rupam, very difficult. dugdha is it possible? Is it okay? Dugdha iti padam asti va iti drashtavyam. Dugdha. Is there any padam by name Dugdha? We'll see. There is some Dugdha word here in Kosha. Halu. No. Dugdha. Can somebody read this Kannada? Halu karayalpatta hasu. Oho. It is referring to the hasu. So we cannot drink the cow. Okay. So Dugdha is the cow that gives milk. It is Napumsakalinga. Cow which has already given the milk. Karayalpatta andre ಹಾಲು ಕೊಟ್ಟಿದ್ದು ಆಯ್ತು ಅಂತ ಅರ್ಥ ಅಲ್ವಾ? Yeah. So then it is referring to ಹೌದು ಸರ್. ಮಹೋದಯ, ಈಗ ನೀವು ಮಧು ವಿಶೇಷಣ ಹೇಳಿದ್ರಲ್ಲ ಮಹೋದಯ, ಅದು ವಿಶೇಷಣಲ್ಲಿ ಹೇಗೆ ಬರ್ತದೆ ಸ್ತ್ರೀಲಿಂಗ ಪುಲ್ಲಿಂಗ ನಪುಂಸಕಕ್ಕೆ? ಉತ್ತಮಂ. ಉಕಾರಾಂತ ಪುಲ್ಲಿಂಗೆ ಗುರು ಶಬ್ದವತ್ ಗುರುಹು ಮಧುಹು. ಉಕಾರಾಂತ ಸ್ತ್ರೀಲಿಂಗ ಧೇನು ಶಬ್ದವತ್ ಮಧುಹು ಧೇನುಹು. ಉಕಾರಾಂತ ನಪುಂಸಕಲಿಂಗಂ ಮಧು ಶಬ್ದವತ್ ಮಧು ಇತ್ಯೇವ. ಮಧು ಮಧುಹು ಮಧುಹು. ಮಧು ಇತಿ ನಪುಂಸಕಲಿಂಗೆ, ಮಧುಹು ಗುರು ಶಬ್ದವತ್ ಪುಲ್ಲಿಂಗೆ, ಮಧುಹು ಧೇನು ಶಬ್ದವತ್ ಸ್ತ್ರೀಲಿಂಗೆ. ಸೊ ಪೀತವತಿ. अहं लिखामि कानिचन वाक्यानि. राज्ञी राज्ञी मीराबाई विषं पीतवती किन्तु न अम्रियत. म्रियते म्रियते म्रियेते म्रियन्ते. अम्रियत नाम मरणं न प्राप्तवती इति अर्थः. हनुमान् जलं पिबन् अपि राम नाम स्मरति. पिबन्ति. अन्यः कोऽपि वाक्यं पिबन्ति. पातुं पीत्वा आपीय. चालिका मद्यपानं पिबन्ति वाहनं चालयति. नास्तु न चालयति. पातुं पाण्डवाः
जलं पातुं तडागं गच्छन्ति पीत्वा तत्र अर्जुनः जलं पीत्वा निस्संज्ञः अथवा मूर्छितः अभवत् आपीय यमौ इत्युक्ते ट्विन्स् नकुलसहदेवौ यमौ अपि जलम् आपीय पतितवन्तौ यमौ नाम नकुलसहदेवौ युगलौ यमौ अपि जलम् आपीय पतितवन्तौ इति कानिचन वाक्यानि। अत्र पाठं समापयामि। ग्रन्थे इतोपि एकं क्रियापदम् अस्ति, धातुः अस्ति नम् धातुः, तस्य रूपाणि सर्वाणि लिखितानि। अत्र एतानि पदानि सन्ति, नम्यते, नम्स्यामि, नन्तव्याः, नमनीयानि। एतदेव भवतां सर्वेषां गृहकार्यं भवति। वाक्यरचना कर्तव्या। गृहकार्यं 1 इति एतं भागम् अहं पर्पल् वर्णे परिवर्तयामि। भवन्तः गृहकार्यत्वेन कुर्वन्तु। समयः अस्ति अग्रिमशनिवासरपर्यन्तम् एतत् कार्यं समापयितुं समयः अस्ति। केवलम् एतानि वाक्यानि एव लेखनीयानि इति नास्ति। स्वस्य अभ्यासार्थं गम् धातोः, पा धातोः, पट् धातोः अपि एतानि रूपाणि स्वीकृत्य यावत् शक्यं तावन्ति वाक्यानि लिखन्तु इति मम इच्छां प्रकटयामि। अस्तु, तर्हि अहं शान्तिमन्त्रम् उक्त्वा रेकार्डिङ्ग् स्थगयामि। तदनन्तरं प्रश्नः अस्ति चेत् पृच्छन्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरि ओम्।